मित्राणि नमस्काराः। ह्यः अस्माभिः तिङन्तप्रकरणे भुवादौ भूधातोः लङ्लकारे रूपाणि साधितानि। अद्य लिङ्लकारे रूपाणि साध्यन्ते। जानन्ति भवन्तः लिङ् द्विविधः अस्ति। अर्थभेदेन प्रयोगभेदात् रूपभेदात् तथा ही विध्यादौ अर्थे यह लिङ् तस्य रूपाणि भिन्नानि भवन्ति। आशिषि अर्थे च यह लिङ् तस्य रूपाणि पृथगेव भवन्ति। अत्र प्रथमं ग्रन्थानुसारं विधिलिङ्गे विधिलिङि रूपाणि साध्यन्ते। तदनन्तरम् आशीर्लिङि रूपाणि वक्ष्यन्ते। विधिलिङ् विधायकं सूत्रं वर्तते विधि निमन्त्रणामन्त्रणाधीष्ट संप्रश्न प्रार्थनेषु लिङ् इति। अस्मादेव सूत्रात् विधि निमन्त्रणामन्त्रणाधीष्ट संप्रश्न प्रार्थनेषु इति पदस्य अनुवृत्तिर्भवति लोट् च इति सूत्रे। तेन लोट् लकारोऽपि विध्यादौ अर्थे भवति। किंच आशिषि लिङ् लोटौ इति सूत्रेण आशिषि अर्थे यथा लोट् लकारो विहितः तथैव आशिषि अर्थे लिङ् लकारोऽपि विधीयते। विध्यादौ अर्थे लिङ् विधायकं सूत्रं पठितम्। अस्मिन् सूत्रे पदद्वयं वर्तते। विधि निमन्त्रणा इत्यादि सप्तमी बहुवचनान्तं पदं लिङ् इति प्रथमैकवचनान्तं पदं धातोः इत्यस्य अधिकारो वर्तते। अतः सूत्रस्य अर्थो जायते विध्यादिषु अर्थेषु धातोः लिङ् लकारो भवति। अत्र शास्त्रकृद्भिः आचार्यैः बहु विचारितं यत् एते विध्यादयः अर्थाः किं लिङ् वाच्याः सन्ति उत लिङ् द्योत्याः सन्ति। अर्थात लिङ् लकारः विध्यादीनाम् अर्थानां वाचकोऽस्ति किंवा द्योतकोऽस्ति। उभयथापि विचारो विहितः। प्रथमं विचार्यतां यदि लिङ् लकारः विध्यादीनां वाचकः तर्हि किं स्यात्। सर्वे लकाराः लः कर्मणि च भावे चाकर्मकेभ्यः इति सूत्रेण कर्तरि कर्मणि भावे च विहिताः। तेषु लकारेषु अयं लिङ् लकारोऽपि वर्तते। अतः लिङ् लकारोऽपि कर्तरि कर्मणि भावे च प्राप्तः अस्ति। तत्र यदि विधि निमन्त्रणामन्त्रणाधीष्ट संप्रश्न प्रार्थनेषु लिङ् इति सूत्रेण अयं लिङ् लकारः विध्यादौ अर्थे विधीयते। यदि अयं लकारः विध्यादीनाम् अर्थानां वाचकः स्वीक्रियते तर्हि किं भविष्यति। विशेषविहितत्वात् इदं सूत्रं बाधकं भविष्यति लः कर्मणि च भावे चाकर्मकेभ्यः इत्यस्य। यतो हि तत् सामान्यं वर्तते। सर्वेषां लकाराणां विधानं तेन कृतम् अस्ति कर्त्रादिषु अर्थेषु। इदं तु
विशेष विहितं सूत्रम् अस्ति। अनेन तु केवलं लिंगः एव लकारस्य विध्यादौ अर्थे विधानं क्रियते अनेन सूत्रेण। अतः विशेष विहितत्वात् अपवादत्वात् इदं सूत्रं बाधकं स्यात् लकर्मणि इत्यस्य। तथा सति किं भविष्यति? विधिलिंगः वाच्यः अर्थः कर्ता न भविष्यति, कर्म न भविष्यति। तदा किं भविष्यति? लिंगादेशः यः तिङ् सः यह सार्वधातुक संज्ञकः तस्मिन् परे शबादि विकरणाः न भविष्यन्ति। यतो हि शबादयः विकरणाः भवन्ति कर्तरि शप् इत्यादिभिः सूत्रैः कर्तृर्थे सार्वधातुके प्रत्यये परे। लडाद्यादेशानां तेवादीनां सार्वधातुक संज्ञा तो भविष्यति, परंतु तेषां प्रत्ययानां यदा कर्ता अर्थः न भविष्यति तर्हि तेषु प्रत्ययेषु परेषु शबादि विकरणाः न भवितुम् अर्हन्ति। शबादि विकरणाभावे स्वर्ग कामो यजेत यजेत इति रूप सिद्धि कथं भविष्यति, भवेत् इति रूप सिद्धि कथं भविष्यति? अयम् एकः दोषः आगमिष्यति। किंच पुरुष व्यवस्था वचन व्यवस्था न सेत्स्यति। ये तो ही जानन्ति भवन्तः। तिङ्वाच्य कारक वाचिनी युष्मदि प्रयुज्यमाने अप्रयुज्यमाने वा लस्य स्थाने मध्यमो भवति। तिङ्वाच्य कारक वाचिनी अस्मदि उत्तमो भवति। उभय भिन्ने युष्मदस्मद् भिन्ने तिङ्वाच्य कारक वाचिनी प्रयुज्यमाने वा अप्रयुज्यमाने वा प्रथमः भवति। तो यदा तिङः वाच्यम एव कारकम न स्यात्, कर्ता न स्यात्, कर्म न स्यात्, तदा कथं पुरुष व्यवस्था भविष्यति, कथं वचन व्यवस्था भविष्यति? कर्तरि लकारे सति कर्तृगत एकत्व विवक्षायां लस्य स्थाने एक वचनम, द्वित्व विवक्षायां द्विवचनम, बहुत विवक्षायां बहुवचनम भवति। कर्मणि लकारे सति कर्मगत एकत्व विवक्षायाम एक वचनम, कर्मगत द्वित्व विवक्षायाम द्विवचनम, बहुत विवक्षायां बहुवचनम भवति। सा व्यवस्था कथं स्यात्? एवं अभिहिता नभिहित व्यवस्थापि छिद्येत। अनभिहिते इत्यस्य अधिकारे कर्मणि द्वितीया इत्यादिभिः सूत्रैः कर्मादिषु कारकेषु द्वितीयादयः विभक्तयः विहिताः सन्ति। अनभिहिते कर्मणि द्वितीया अभिधानं च प्रायेण तिङ् कृत तद्धित समासैः। तिङा यदा कर्ता अभिहितो भवति तदा तस्मिन् कर्तरि तृतीया न भवति, किन्तु प्रातिपदिकार्थ मात्रे प्रथमैव भवति। तिङा यदा कर्म अभिहितं भवति तदा तस्मिन् कर्मणि द्वितीया न भवति, किन्तु अभिहिते प्रथमैव भवति। इयं व्यवस्था अस्ति। सा व्यवस्था कथं स्यात्? यदि विधिलिङ्गः विध्यादिवाचकत्वं स्वीक्रियते तदा लह कर्मणि च भावे चाकर्मकेभ्यः इति सूत्रस्य बाधे विधिलिङ्गः अर्थः कर्ता न भविष्यति, कर्म न भविष्यति। तदा एताः समस्याः सन्ति।
अतः एकम इदम मतम यत् लकारः लिंग लकारः विद्यादीनाम् अर्थानां वाचको नास्ति अपितु द्योतकः अस्ति। वाच्याः अर्थाः कर्तृकर्मादयः एव सन्ति। एते विद्यादयः अर्थाः लकार द्योत्यार्थाः सन्ति। अतः बाध्य बाधक भावो नास्ति। अतएव उक्तम एषु द्योत्येषु येषु अर्थेषु द्योत्येषु। एते अर्थाः विद्यादयः विधिः निमन्त्रणम् आमन्त्रणम् अधीष्टः संप्रश्नः प्रार्थनं च द्वन्द्वस्य विग्रहो विधेयः विधिश्च निमन्त्रणं च आमन्त्रणं च अधीष्टश्च संप्रश्नश्च प्रार्थनं च इति विधि निमंत्रण आमंत्रण अधीष्ट संप्रश्न प्रार्थनानि तेषु प्रार्थनेषु। एते अर्थाः द्योत्यार्थाः सन्ति। अतः नास्ति कश्चन दोषः नास्ति काचन आपत्तिः सर्वं सिद्धं भवति। एकः अयं पक्षः येषु अर्थेषु द्योत्येषु शत्सु धातोः लिंग लकारो भवति। अपरश्च विचारः अयमपि वर्तते यत् यथा लः कर्मणि च भावे चाकर्मकेभ्यः इति सूत्रेण लकाराः कर्मणि कर्तरि भावे च विधीयन्ते। अतः कर्तृकर्म भावाः लकारवाच्याः अर्थाः सन्ति। तथैव विधि निमन्त्रणामन्त्रणाधीष्ट संप्रश्न प्रार्थनेषु लिंग अनेन सूत्रेण लिंग लकारः विद्यादौ अर्थे विधीयते। तेन विद्यादयः अर्थाः अपि लिंगवाच्याः एव सन्ति। किन्तु विद्यादौ वाच्ये सत्यपि लः कर्मणि च इति सूत्रस्य अनेन सूत्रेण बाधकतापत्तिर्नास्ति। यतो हि सामान्य विशेष भावे सत्यपि सत्यम लः कर्मणि च इति सामान्य सूत्रम विधि निमंत्रणा इत्यादि विशेष सूत्रम वर्तते। तथापि बाध्य बाधक बाधक भावो अनयोः सूत्रयोः मध्ये नास्ति। कुतः विरोधाभावात्। कश्चन विरोधो नास्ति। येन बाध्य बाधक भावः स्वीक्रियेत। लः कर्मणि च इति सूत्रेण यथा अन्ये सर्वे लकाराः कर्तरि कर्मणि भावे च भवन्ति तथैव अयं विधि लिंग लकारोपि कर्तरि कर्मणि भावे च स्यात्। किंच विधि निमंत्रणामंत्रणाधीष्ट इत्यादि सूत्रेण अयं लिंग लकारः विद्यादौ अर्थे अपि स्यात्। का हानिः को विरोधः। कश्चन विरोधो नास्ति। अतः विद्यादयः अर्थाः लिंगवाच्याः अपि स्वीकर्तुं शक्यन्ते एव। अस्मिन् पक्षे अपि कोऽपि दोषो नास्ति। दोषः तदा स्यात् यदा अनयोः सूत्रयोर्मध्ये बाध्य बाधक भावः स्यात्। परन्तु विरोधाभाव कारणात् बाध्य बाधक भावस्य अभावे कश्चन दोषो नास्ति। अतः इदं स्वीकर्तव्यं यत् विद्यादि विशिष्टे कर्तरि विद्यादि विशिष्टे कर्मणि लिंग लकारो भवति। लिंग लकारो भवति विद्यादि विशिष्टे कर्त्रादौ अर्थे। एवं स्वीकारे न कापि आपत्तिः न कश्चन दोषः न कापि हानि। अतएव पक्षांतरम अपि उक्तम वाच्येषु वा। इदम उभयम अपि मतम भाष्ये विस्तरसः वर्णितम निर्णीतम अस्ति। द्योत्यत्वं वा स्वीक्रियताम वाच्यत्वं वा स्वीक्रियताम उभयथापि सिद्ध्यति। अतः उभौ अपि पक्षौ अत्र सूत्रार्थ काले वृत्तौ आचार्येण
है तत्र भगवता घट्टोजी दीक्षित महोदयेन वर्णितम् एषु अर्थेषु द्योत्येषु वाच्येषु वा। केषु अर्थेषु? विधौ, निमंत्रणे, आमंत्रणे, अधीष्टे, संप्रश्ने, प्रार्थने च। प्रार्थनम अस्ति अर्थ। एषु अर्थेषु द्योत्येषु वा वाच्येषु वा धातोः लिंग लकारो भवति। सूत्रार्थः संजातः। इदानीं विचारणीयं विधि शब्देन अत्र कः अर्थः विवक्षितः। यतो हि लोके शास्त्रे च तत्र तत्र प्रसंगे शब्दस्य अस्य अन्यः अन्यः अर्थः प्रसिद्धो भवति। एकं तु विधिशास्त्रम् अस्ति, न्यायालये यत् प्रचलति संविधान शास्त्रम विधि शास्त्रम, तस्य अत्र नास्ति प्रसंगः। लोके कस्यचन वस्तुनः कस्यचन वा कार्यस्य या प्रक्रिया भवति, निर्माण प्रक्रिया, कार्यकरण प्रक्रिया, सा प्रक्रियापि विधि शब्देन उच्यते। कस्यापि वस्तुनः निर्माणस्य काचन एका प्रक्रिया भवति, पक्वान्न निर्माणस्य प्रक्रिया भवति, सा प्रक्रिया अपि विधिः उच्यते। पायस निर्माण विधिः, यवागु निर्माण विधिः, व्यंजन निर्माण विधिः, वस्तुनः वस्त्रस्य निर्माण विधिः, तेषां तेषां वस्तूनां निर्माण विधि, काष्ठोपकरणादीनां निर्माण विधि, या वस्तुनः निर्माणस्य पूर्वापर्य क्रमः। प्रथमम् इदं कर्तव्यं, तदनन्तरम् इदं कार्यं कर्तव्यम्, अनन्तरम् इदं कर्तव्यम्, एका प्रक्रिया भवति। सा प्रक्रियापि विधि शब्देन उच्यते, किन्तु अत्र तेनापि नास्ति अभिप्रायः। अत्र विधि शब्दस्य कः अभिप्रायः? उक्तं विधिः प्रेरणम्। अयं प्रेरणात्मको विधिः लौकिकोऽपि भवति, शास्त्रीयोऽपि भवति। शास्त्रकाराणां यः आदेशः, निर्देशः, आज्ञा, सोऽपि विधिर्भवति। मा हिंस्यात् सर्वभूतानि, शास्त्रकारस्य निर्देशः। सत्यं ब्रूयात्, प्रियं ब्रूयात्, न ब्रूयात् सत्यम अप्रियम, प्रियम च नानृतं ब्रूयात्, एष धर्मः सनातनः। विधिः अस्ति सत्यं ब्रूयात्, सत्यवचनम् एव उच्चारणीयं, नानृतं। शास्त्रकाराणां विधि। लोके विधि, लोके ये ज्येष्ठाः भवन्ति, गुरुवः भवन्ति, पितरः भवन्ति, नियोजकाः भवन्ति, ते अधीनस्थान् नियोज्यान्, पितरः बालान्, गुरवः शिष्यान् नियोजयन्ति, प्रवर्तयन्ति, प्रेरयन्ति। तत्कर्तृकं यत् प्रेरणं तत्प्रेरणम् एव अत्र विधि शब्देन उच्यते। अतः प्रेरणम् इत्यस्य व्याख्यानं कृतम् आचार्येण भृत्यादेर् निकृष्टस्य प्रवर्तनम्। यः स्वामी भवति, नियोजकः, सः नियोज्यं भृत्यं कर्म कर्तुं प्रवर्तयति, प्रेरयति। त्वम् इदं कार्यं कुरु। विद्यादौ अर्थे लोट अपि भवति। त्वम् इदं कार्यं कुर्याः, त्वम् इदं कार्यं
संपादयेः साधयेः। यथा ओदनम भवान पचेत, त्वम ओदनम पचेः। गुरुः शिष्यम आज्ञापयति, व्याकरणम अधीष्व, वेदम पठ। वेदो नित्यमधीयताम् तदुदितं कर्म स्वनुष्ठीयताम्। स्मर्यते भगवतः जगद्गुरोः शंकराचार्यस्य वचनम्। अत्र लकारः कर्मणि वर्तते। वेदो नित्यमधीयताम्, भवद्भिः सर्वैरपि नित्यं वेदः अधीयताम्, अर्थात भवद्भिः वेदाध्ययनं कर्तव्यम्। गुरूणाम् अयम् आदेशः। यह गुरूणाम् आदेशः, पितॄणाम् आदेशः, नियोजकानां स्वामिनाम् आदेशः। कर्मणि यत् प्रवर्तनं, कर्म कर्तुं यत् प्रेरणं, तत् प्रेरणम् अत्र विधि शब्दस्य अर्थः ग्रहीतव्यः। ज्ञातं विधि प्रेरणं भृत्यादेर निकृष्टस्य अधीनस्थस्य प्रवर्तनं, कर्मणि प्रवर्तनं, तस्मिन् तस्मिन् कर्मणि यदा यत् कर्म कर्तव्यम् उपस्थितं तस्मिन् कर्मणि यत् नियोजकादीनां भृत्यादीन् प्रति प्रेरणं, प्रेरणात्मकं वाक्यं भवति, तत् भवति अत्र विधि शब्देन ग्राह्यम्। विधि प्रेरणं गृहीतः अर्थः। काचित् शंका तु नास्ति, अस्पष्टता तु नास्ति। विधि शब्दस्य अर्थः गृहीतः, विधि प्रेरणम्। अपरः अर्थः अस्ति निमन्त्रणम्, तृतीयश्च अर्थः अस्ति आमन्त्रणम्। लोके अस्माभिः प्रायेण निमन्त्रणामन्त्रणयोः साङ्कर्यं विधीयते। आमन्त्रणे अर्थेपि निमन्त्रण शब्दस्य प्रयोगः क्रियते, निमन्त्रणे अर्थेपि आमन्त्रण शब्दस्य प्रयोगः क्रियते। परन्तु शास्त्रकारैः द्वयोः निमन्त्रणामन्त्रणयोः स्पष्टतया भेदः कृतः। कथं भेदः कृतः? निमन्त्रणं नाम आवश्यके श्राद्ध भोजनादौ दौहित्रादेः प्रवर्तनम्। श्राद्ध कर्म भवति पितॄणां कृते, तत्र ब्राह्मणाः भोजयितव्याः। भोजनार्थं ब्राह्मणाः निमन्त्र्यन्ते। जनाः ब्राह्मणान् निमन्त्रयन्ति। किमर्थं? भोजनार्थं। भवन्तः मद्गृहम् आगच्छन्तु, मद्गृहे अमुकामुकस्य पितुः मातुः पितामहस्य मातामहस्य पितामह्याः मातामह्याः श्राद्धं वर्तते, तत्र भवद्भिः भोक्तव्यम्। अहं भवतः निमन्त्रयामि इत्युक्ते यः निमन्त्रणं स्वीकरोति तस्य तस्मिन् श्राद्ध भोजन काले उपस्थितिः आवश्यकतया अनिवार्य रूपेण ग्राह्या भवति। अवश्यम् एव निमन्त्रितैः ब्राह्मणैः उपस्थातव्यम्। इच्छा भविष्यति तर्हि गमिष्यामि, यदि इच्छा नास्ति तर्हि न गमिष्यामि इति न मन्तुं शक्यते। एवं नास्ति। यतोहि यावत् पर्यन्तं निमन्त्रयिता यजमानः
निमंत्रितान् सर्वान् ब्राह्मणान् न भोजयति तावत्पर्यन्तं सः स्वयं भोक्तुं समर्थो न भवति। यदि अष्टोत्तर शत संख्याकान् ब्राह्मणान् निमंत्रयति तदा सप्तोत्तर शत संख्यकेषु ब्राह्मणेषु भुक्तेषु अपि यदि एकः ब्राह्मणः अभुक्तः वर्तते, अनुपस्थितः वर्तते, तर्हि तस्य व्रतं पूर्णं न संजातम्, यदा तेन पारणं कर्तुं न शक्यते। सर्वेषु निमंत्रितेषु ब्राह्मणेषु भुक्तेषु शतसु एव सः निमंत्रयिता ब्राह्मणः यजमानः स्वयं भोक्तुं समर्थो भवति, नान्यथा। अतः तत्र उपस्थितिः आवश्यक रूपेण, अनिवार्य रूपेण दातव्यैव। केन? निमंत्रितेन पुरुषेण उपस्थितिर्दातव्यैव। उक्तम् आवश्यके। आवश्यके श्राद्ध भोजनादौ दौहित्रादेः। दौहित्रादेः इत्युक्तं यतोहि श्राद्धादौ दौहित्रादीनां भोजनम् अतीव श्रेयस्करं भवति, पुण्यहेतुर्भवति। दौहित्रं जानन्ति, दुहितुः अपत्यं दौहित्रः, सुतायाः पुत्रः दौहित्रः। तस्य भोजनं यदि भवति श्राद्धादौ तर्हि तस्य महत् फलं भवति। अतएव दौहित्रादेः इत्युक्तम्। दौहित्रः उतुपस्तिलः श्राद्धे पवित्राणि। अयं निमन्त्रण शब्दस्य अर्थः अस्ति। तत्र उपस्थितिः अनिवार्या भवति। किन्तु आमन्त्रणे कामचारो भवति। कस्मिन्नपि कार्ये केनापि आमन्त्रणं दत्तं, जनाः आमन्त्रिताः, तेषु आमन्त्रितेषु येषां समयः अस्ति, इच्छा अस्ति, ते उपस्थिताः भवन्ति, अन्ये उपस्थिताः नापि भवन्ति। तथापि न काचन बाधा, न कश्चन दोषः। इदानीं विवाहादि समारोहेषु बहवः सहस्रसंख्यकाः जनाः आमन्त्र्यन्ते, तत्र बहवः उपस्थिताः भवन्ति, केचन उपस्थिताः न भवन्ति। ये उपस्थिताः सन्ति तेषां स्वागतम्, ये उपस्थिताः न सन्ति ते पुनः न अन्विष्यन्ते। तत्र तु अन्वेषणम् आवश्यकम्। ओहो, अमुक जनः न आगतः, तत्र प्रेषयन्ति जनान्, गच्छतु, अयं निमन्त्रितः जनः वर्तते, तं प्रति गच्छन्तु, आनयन्तु। अत्र तथा नास्ति। सत्यनारायण व्रत पूजा कथायाम् आमन्त्रणं दीयते ग्रामवासीभ्यः, सर्वेभ्यः जनेभ्यः आमन्त्रणं दीयते। तस्य आमन्त्रणस्य कृते ग्रामेषु हकार शब्दस्य प्रयोगः भवति। हकारो दीयते। भोः, अद्य सायंकाले प्रदोषसमये भवति सत्यनारायण व्रत पूजा। सायंकाले अस्माकं गृहे भगवतः सत्यनारायणस्य व्रत पूजा वर्तते। तस्यां पूजायां भवन्तः उपस्थिताः भवन्तु। उपस्थाय प्रसादं स्वीकुर्वन्तु। जनाः आगच्छन्ति, प्रसादं गृह्णन्ति, स्वगृहं गच्छन्ति। तत्र आगमने कामचारः वर्तते। ये समर्थाः भवन्ति ते आगच्छन्ति, अन्ये नापि आगच्छन्ति। अयं भेदः अस्ति निमन्त्रणामन्त्रणयोः। सभासु सम्मेलनेषु आमन्त्रणं भवति। तत्र ये आगच्छन्ति ते आगच्छन्ति, ये न आगन्तुं शक्नुवन्ति ते नागच्छन्ति।
आवश्यके श्राद्ध भोजनादौ दौहित्रादेः प्रवर्तनं प्रवर्तनं प्रेरणम् आगच्छन्तु भवन्तः इति निमन्त्रणम् अस्ति। और आमन्त्रणम् इत्यत्र कामचारस्य स्वेच्छायाः अनुज्ञा अभ्यनुज्ञानं भवति। यदि भवन्तः आगन्तुं शक्नुवन्ति तर्हि भवतां स्वागतम् आगच्छन्तु इत्येवं भवति। अधीष्टः सत्कार पूर्वको व्यापारः। यथा कश्चित् पिता स्वकीयं पुत्रं सह आदाय कस्यचित् विदुषः स्थाने वासस्थाने गच्छति, तत्र विद्वांसं निवेदयते, अयि भोः भवान् कृपां कृत्वा कृपया मदीयम् इमं पुत्रं बालकं इदं शास्त्रम् अध्यापयन्तु, भवतां महान् अनुग्रहो भविष्यति, मदुपरि अहम् अनुगृहीतो भविष्यामि, भवतां कृपया इत्येवं प्रार्थनापूर्वकं यत् अध्यापने कर्मणि प्रवर्तयति कंचन विद्वांसं कोऽपि जनः तदुच्यते किम् अधीष्टः। अधीष्टो नाम सत्कार पूर्वको व्यापारः, आदर पूर्वकं सम्मान पूर्वकं कस्मिंश्चित् कर्मणि प्रवर्तनम् तदुच्यते अधीष्टः। भवान् कृपया मदीयं बालकम् अध्यापयतु। प्रवर्तनायां लिङ् इत्येव सुवचम्। येषु चतुर्षु अर्थेषु प्रवर्तना वर्तते, प्रेरणा वर्तते। विधौ अपि प्रेरणं, विधिः प्रेरणं शब्देनैव उक्तं, तत्रापि प्रेरणा वर्तते। निमन्त्रणे अपि प्रेरणा वर्तते, भवान् भोक्तुम् आगच्छतु मदीयगृहे। आमन्त्रणेऽपि प्रेरणा वर्तते, भवन्तः सर्वे आमन्त्रिताः सन्ति, कृपया आगच्छन्तु। अधीष्टेऽपि प्रेरणा वर्तते, भवान् कृपया मदीयं पुत्रम् अध्यापयतु इति। प्रेरणा सर्वत्र वर्तते, प्रेरणा प्रवर्तन चतुर्षु अपि अर्थेषु वर्तते। अतः एकेनैव शब्देन प्रवर्तनायाम् इत्यनेन सर्वम् इष्टं सिद्ध्यति। येषु चतुर्षु अपि अर्थेषु लिङ् विधानं भवितुम् अर्हति। अतः प्रवर्तनायां लिङ् इति संक्षिप्तं वाक्यं कर्तुं शक्यते इति ग्रन्थकारस्य आशयः। तर्हि चतुर्णाम् उपादानं किमर्थं? प्रपञ्चार्थं, प्रपञ्चः विस्तरार्थम् इति। अत्रैव विरम्यते। ओम शांति शांति शांति।